ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभ्रविजयतेतरां पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अदादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे अष्टमः पाठः गतपाठः प्रवृत्तः। अस्मिन् अष्टमे पाठे सर्वादौ वयं पठितवन्तः तत्र इणगतौ इति धातोः रूपाणि। तत्र शास्यन्ताः परस्मैपदिनः आरब्धः। तत्र इणगतौ इति प्रथमः एव धातुः। एति इतः यन्ति इत्यादीनि उदाहरणानि अत्र साधितानि। तत्र बहुवचने इणो यण् इति विशेषः पठितः। अजादौ प्रत्यये इणोपवादः यन्ति इति पठितम्। ततः लिटि याय इति पठितम्। द्विवचने बहुवचने तु दीर्घ इणः किति इति विशेषः पठितः। इणोऽभ्यासस्य दीर्घः स्यात् कितिरिति इति सूत्रस्य अर्थः दृष्टः। ईयतुः ईयुः इययिथ इयेथ इत्यादीनि रूपाणि च साधितानि। ततः ऐत् ऐताम् आयन् इयात् इयात् इत्यादीनि च साधितानि। ततः सूत्रं पठितम्। एतेर्लिङि उपसर्गात् परस्य इणो ह्रस्वः स्यात् किति लिङि इति अस्य अर्थः दृष्टः। ततः निर्यात् इति उदाहरणं साधितम् उपसर्गपूर्वकतया। अभियात् इत्यत्र ह्रस्वः न भवति। पूर्वान्तवद्भावं परादिवद्भावं च आश्रित्य, कुतः उभयत आश्रयेण नान्तादिवत् इति न्यायात्। प्रत्युदाहरणं दृष्टं समेयात्। समीयात् इति प्रयोगः अपि साधितः, परन्तु सः भौवादिकस्य इ इति धातोः भवति, आदादिकस्य तु न भवति इत्युक्तम्। ततः इणो गा लुङि इति सूत्रं पठितम्। लुङि इण् धातोः स्थाने गा इति आदेशः भवति। सिचः लुकि सति अगात् अगाताम् अगुः गाति साहुवाबुभ्यः सिचः परस्मैपदेषु इत्यनेन सिजृक्। ततः इङ् अध्ययने इति धातुः पठितः। अयं नित्यम् अधिपूर्वः प्रयुज्यते। अधीते अधीयाते अधीयते इत्यादीनि रूपाणि साधितानि। ततः गाङ् लिटि इति सूत्रं पठितम्। इणो ङाङ् स्यात् लिटि लावस्थायां विवक्षिते वा इति सूत्रस्य अर्थः दृष्टः। अधिजगे अधिजगाते अधिजगिरे इति उदाहरणानि पठितानि। अध्येता अध्येष्यते अध्ययै इत्यादीनि अन्यानि उदाहरणानि साधितानि। गुणायादेशयोः कृतयोः उपसर्गस्य यण् पूर्वं धातु उपसर्गेण पश्चात् साधनेन युज्यते इति दर्शने अन्तरङ्गत्वात् गुणात् पूर्वं सवर्णदीर्घः प्राप्तः अणेरध्ययने वृत्तमिति निर्देशान् न भवति। अध्ययीत तत्रोक्तम् अणेरध्ययने वृत्तम् इति निर्देशान् न भवति। कः सवर्णदीर्घः एवं खलु। अध्ययीत परत्वादियं तत आटवृद्धिः अध्यय्याताम् अध्यय्यत अध्ययी अध्यैवहि अध्यैमहि अधीयीत अधीयाताम् अधीध्वम्
अधीय अधीयि अध्येशिष्ट। ततश्च अन्योऽपि कश्चन विशेषः तत्र पठितः विभाषा लुङ्लृङोः इति। ततः पूर्वं गाङ् लिटि इत्यपि कश्चन विशेषः पठितः खलु। इणो गाङ् स्यार् लिटि लाभस्थाने विवक्षिते वा एवम् एवं सम्यक्। आम्, विभाषा लुङ्लृङोः इणो गाङ् वा स्यात् इति उक्तं। ततः गाङ् कुटादिभ्यो ण्यणिनित् इति सूत्रं पठितं। ङाङादेशात् कुटादिभ्यश्च परे ङितः प्रत्ययाः ङितः स्युः इति पठित्वा ततः घुमास्थाकापादाहातिसाङ्घलि इति ईद्विदः एकं सूत्रं पठितम्। येषामातः ईत् स्यात् हलादौ ङित्यार्धधातुके इति तत्र पठितम्। अध्यगीष्ट अध्ययिष्ट अध्यगीष्यत अध्ययिष्यत इति इमानि रूपाणि तत्र साधितानि। एवञ्च महानेव कश्चन विशेषः इङ् अध्ययने इति धातुगतः अस्माभिः तत्र पठितः। अधुना तावत् तत्र अग्रे धातुः भवति इक्स्मरणे। अयं पठनीयः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः काश्चन पठामः पौर्वापर्यसम्बन्धस्थापनाय। अध्यगीष्यतेति विभाषा लुङ्लृङोः इति गाङादेशे स्ये तस्य गाङ्गुडादिभ्यो ण्यणित इति ङित्वे घुमास्ताकापादाहातिसाङ्घलिति ईत्वे अटियणिषत्वमिति भावः अध्यगीष्येतामित्यादि ङाभावपक्षे आह अध्ययिष्यतेति अध्ययिष्येतामित्यादि। सम्यक् इति एतावान् विशेषः गते पाठे प्रवृत्तः। अयञ्च अष्टमः पाठः अदादिप्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् अदादिप्रकरणस्यास्य नवमः पाठः अस्माकं क्रमे आरब्धो भवति। तत्र आदौ तावत् किं कथयति व्याख्याता इति पश्यामः। कथयति इक्स्मरणे अयमपि इति मूले पश्यन्तु। अयमप्यधिपूर्वः अधि उपसर्गपूर्वकतयैव अस्यापि प्रयोगः भवति। कथयति इङ् धातुवदयमपि धातुः नाम अयमपि धातुः नित्यम् अधिपूर्वकः इत्यर्थः। एवं किल। अग्रे कथयति ननु धातुपाठे इङम् अधिकृत्य नित्यम् अधिपूर्वकः इति वचनात् भूवादिसूत्रभाष्याच्च इङो नित्यम् अधिपूर्वकत्वं युक्तम्। अस्य तु तथात्वे किं प्रमाणम् इत्याह अधीकर्थेति अधीकर्थत येषां कर्मणि सूत्रं पठितं खलु कारकप्रकरणे भवन्तः स्मरेयुः। कथयति तत्र हि अधीकर्थेत्यनेन स्मरणार्थकधातुर्विवक्षितः इग्धातोः अधिपूर्वकत्वाभावे अपि स्मरणार्थकत्वे इगर्थेत्येतावतैव स्मरणार्थकधातु लाभात् तत्र अधीति व्यर्थं स्यात् वा न वा? एवं खलु। तथापि तत्र अधीति अधि इति पूर्वकत एव नाम अधिपूर्वकः एव धातुः सूत्रे पठितः। अतः एतन्निर्देशात् अथवा एतल्लिङ्गात् अयम् अपि धातुः नित्यम् अधिपूर्व एव प्रयुज्यते। कथयति अतः
इग्धातुरयं नित्यम् अधिपूर्वक एव स्मरणार्थ इति ज्ञायते इति भावः। सूत्रकारस्य व्यवहारः एव अस्मिन् सिद्धान्ते अथवा एतत् सिद्धान्तप्रतिपादने ज्ञापको भवति इति भावः। सम्यक्। ततः अग्रे उक्तं खलु अन्यथा इगर्थ इत्येव ब्रूयात्। अयं विषयः पठितः। सम्यक्। अधिगर्थः येषाम् इति न वदेत्। समीचीनम्। अग्रे वार्तिकमस्ति। इण्वदिक् इण्वदिकः इति वक्तव्यम्। तत्र इण्वत् इति अव्ययपदं भवति। वति प्रत्ययान्तम् अव्ययपदं भवति। इकः इति षष्ठ्यन्तं भवति। इति वक्तव्यम् इति अव्ययं भवति। वक्तव्यमिति प्रथमान्तं भवति। एवं खलु। ततः कः अर्थः वार्तिकस्य स्पष्टः एव न। इण्वत्कार्यम् इकः अपि भवति। कथिति व्याख्या षष्ठ्यन्तात् वतिः। इण्वत् इत्यत्र वतिप्रत्ययः यः वर्तते तद्धितेषु अस्माभिः पठितः सः षष्ठ्यन्तात् वर्तते इति भावः। इणः यत्कार्यम् इणो इण् इत्यादि पूर्वं यत् पठितं यद्यत् पठितं तद् इको भवति इत्यर्थः। तद् अस्य इक् इति धातोः अपि भवति इति भावः। सम्यक्। तर्हि तत्र मूले वयं पश्यामः यदि अधियन्ति इति प्रयोगः उक्तः वर्तते। नायं प्रयोगः तत्र एकवचनस्य वा बहुवचनस्य एकवचनस्य अथवा द्विवचनस्य। अयं प्रयोगस्तु प्रथमपुरुषस्य बहुवचनस्य वर्तते। एकवचनस्य प्रयोगं व्याख्याता कथयति अध्येति अधीतः इति सिद्धवत्कृत्याः अधीयन्ति मूले उक्तं खलु। कथयति अन्तादेशे इञ अपवादः इङः अपवादोऽयं भवति। इणो यण् इति यण् इति भावः। यण् भवति। इङ अपवादः इणो यण् इति यण् इति भावः इति पूर्णविरामः मध्ये नापेक्षितः वा इति चिन्तयामि। अस्तु। मध्यमपुरुषस्य रूपाणि कथयति अध्येषि अधीतः अधीथ। उत्तमपुरुषे कथयति अध्येमि अधीवः अधीमः। सम्यक् इति। ततः अग्रे लिट् लकारः वर्तते। व्याख्याता लिटः एकं रूपं कथयति अधीयाय कथयति अतुसि तु द्वित्वे कृते अधि इ अतुस् इति स्थिते इणो यण् इति द्वितीयस्य इकारस्य यणि प्रथमस्य इकारस्य दीर्घ इणः किति इति दीर्घे सवर्णदीर्घः अधीयतुः तत्र ईयतुः इति साधितमासीत् भवन्तः स्मरेयुः अधीयुः एवं खलु। इति प्रथमपुरुषे इदं भवति। मध्यमपुरुषे अधीयिथ अधीयेथ विकल्पेन एवं खलु ईडागमः। अधीयथुः अधीय इति मध्यमपुरुषः। उत्तमपुरुषः अधीयाय अधीयय उत्तमो वा एवं खलु अधीयिव अधीयिम इति इमानि रूपाणि भवन्ति। ततः लुट् भवति अग्रे अध्येता। कथम् अध्येता अध्येतारौ अध्येतारः अध्येतासि अध्येतास्थः अध्येतास्थ अध्येतास्मि अध्येतास्वः अध्येतास्मः अध्येष्यति। पश्यन्तु लृटि एकं रूपं दत्तमस्ति व्याख्यात्र अन्यानि रूपाणि वयं वदामः। अध्येष्यति अध्येष्यतः अध्येष्यन्ति अध्येष्यसि अध्येष्यथः अध्येष्यथ अध्येष्यामि अध्येष्यावः अध्येष्यामः। सम्यक्। लोटः
रूपं कथयति व्याख्याता प्रथमपुरुषे कथयति अध्येतु अधीतात् अधीताम् अधीयन्तु अधीः अधीतात् अधीतम् अधीता अध्ययानि अध्ययाव अध्ययाम सम्यक्। ततः लङ्लकारे कथयति अध्ययीत् अध्ययिताम् अध्यायन् एवं खलु। तद् आटश्च उपसर्गानन्तरम् आडागमः वृद्धिश्च। अध्यैः अध्ययितम् अध्ययिता अध्यायम् अध्यैव अध्ययिम इति सिद्धवत्कृत्या लुङ्याः नैव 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 तत्र अध्यायम् इति तु लुङ् उत्तमपुरुषस्य रूपाणि खलु इमानि। अध्यायम् अध्यैव अध्ययिम इति सिद्धवत्कृत्याः लुङ्याः। कथं लुङि मध्ये न्यौपि द्वौ लकारौ स्तः खलु। विधिलिङ्गकारः आशीलिङ्गकारश्च। अतः विधिलिङ्गे कथं रूपाणि अधीयात् अधीयाताम् अधीयुः अधीयाः अधीयाताम् अधीयात अधीयाम् अधीयाव अधीयाम। आशीलिङ्गकारे अधीयात् अधीयास्ताम् अधीयासुः अधीयाः अधीयास्तम् अधीयास्त अधीयासम् अधीयास्व अधीयास्म सम्यक्। ततः लुङ्लकारे अध्यगात् अध्यगाताम् अध्यगुः अध्यगात् इति कथयति व्याख्याता। मूलेपि अध्यगात् इत्युक्तं खलु कथयति इण्वत्वात् इणोगानु इति गादेशे गातिस्थागुभाभूव्यस्य च परस्मैपदेषु इति सिचौ लुकालुप्तत्वात् घुमास्तागापाजहातिताम् इति इत्थन्न। अतः अध्यगात् तत्र अगात् इति साधितमासीत् स्मरन्ति किल लुङि इङ् इणगतौ इत्यत्र अध्यगातां द्विवचने बहुवचने अध्यगुः मध्यमपुरुषे अध्यगाः अध्यगातम् अध्यगात अध्यगां व्याख्याता कथयति अध्यगाम् अध्यगाव अध्यगाम। ततः लृङः रूपं कथयति अध्यैष्यत्। अन्यानि रूपाणि कथम् अध्यैष्यत् अध्यैष्यताम् अध्यैष्यन् अध्यैष्यः अध्यैष्यतम् अध्यैष्यत अध्यैष्यम् अध्यैष्याव अध्यैष्याम इति इमानि रूपाणि भवन्ति सम्यक्। अग्रे कथयति केचित्त्विति मूले पश्यन्तु। केचित्तु आर्धधातुकाधिकारोक्तस्य एव अतिदेशमाहुः तन्मते यण न तथा च भट्टिः। अस्तु तत् पश्यामः अग्रे। आदौ केचित्तु आर्धधातुकाधिकारस्य नैव आर्धधातुकाधिकारोक्तस्यैवातिदेशमाहुः इति एतावत्याः पङ्क्तेः समन्वयनं कुर्मः। आर्धधातुके इत्यधिकारे इणोगालुङ् इति सूत्रे एतद्वार्तिकपाठस्य भाष्ये दर्शनात् तदधिकारोक्तानामेव कार्याणाम् उपस्थितत्वात् इति भावः। तन्मते यणनेति इणो यण उक्तं खलु। तन्मते यण् कथयति इणो यण इत्यस्य आर्धधातुकाधिकारस्थत्वाभावात् नातिदेशः इत्यर्थः। तेन झोन्तादेशे इयङि सवर्णदीर्घे अधीयन्ति इत्याद्युह्यम् अस्माभिः किं साधितम् अधीयन्ति इति साधितम् एवं खलु इति भावः कथयति। तथा च भट्टिः मूले उक्तं खलु व्याख्याता कथयति राघवयोः अधीयन् इति मूले पश्यन्तु ससीतयोराघवयोरधीयन् इति कथयति अधीकर्ततेषां कर्मणि इति षष्ठी राघवौ स्मरन् इत्यर्थः। इन्धारयोः शत्रकृत्स्न इत्यत्र अधीयन् इति भवति खलु कथयति अधिपूर्वकात् इग्धातोः लटः शतरी शपो नाम इक्स्मरणे शपोलुकि इकारस्य इं सवर्णदीर्घे अधीयत इति शत्रन्तासूदवत्तौ सौरूपं किम् अधीयन् इति भावः सम्यक् इति मतान्तरमादाय कश्चन विमर्शः अत्र कृतः
सम्यक्। अग्रे सूत्रं भवति वीगतीति। तत्र क्षन्तव्यः धातुः भवति 48उत्तरसहस्रतमः धातुः भवति। वी गतिव्याप्तिप्रजनकान्त्यसनखादनेषु कान्ति असनखादनेषु इति एषु अर्थेषु अयं धातुः भवति। के अर्थाः उक्ताः? गत्यर्थः, पुनः व्याप्तिः, पुनः प्रजनं, कान्तिः, असनं क्षेपणं प्रायः, खादनेषु कथयति। अजेर्व्यघञपोः इति सूत्रभाष्यरीत्या अस्य आर्धधातुके नास्ति प्रयोगः इति शब्देन्दुशेखरे स्थितम्। सम्यक्। आर्धधातुकलकारे अस्य रूपाणि एव न भवन्ति इत्युच्यते एतेन। सम्यक्। अस्तु, पश्यामः किं कथयति। कथयति वियन्ति। मूले पश्यन्तु किं कथयति। प्रजनं गर्भग्रहणं, गर्भस्य ग्रहणं प्रजनम् इति भवति। असनं क्षेपणं, वेति वीतः वियन्ति। कथयति एकाच्त्वात् यणाभावात् इयङीति भावः, क्व वियन्ति इत्यत्र इति भावः। एवं खलु। ततः मध्यमपुरुषस्यापि रूपं प्रदत्तमस्ति खलु। वेषि, वेमि, वेषि द्विवचने मध्यमपुरुषस्य, द्विवचने वीथः, बहुवचने वीथः, द्विवचने वीथः, बहुवचने वीथः, उत्तमपुरुषस्य उत्तमपुरुष एकवचनस्य रूपं मूले प्रदत्तं वर्तते वेमि। वेमि, वीवः, वीमः इति इमानि रूपाणि भवन्ति। सम्यक्। ततः कथयति लोटि वेतु वीतात् वीतां वियन्तु। तत्र व्याख्यात्र प्रतिपाद्यमानमेव अस्ति खलु। नाम आर्धधातुकप्रयोगाः न भवन्ति, अतः साक्षात् लकाराणामेव चर्चां कुर्वन् अस्ति व्याख्याता। लोटि वेतु वीतात् वीतां वियन्तु इति सिद्धपदकृत्याः विहीति मूले पश्यन्तु। विहि कथयति हेः अपित्वेन ङित्वान् नगुण इति भावः। वीतात् वीतं वीत वयानि वयाव वयाम इति। अग्रे कः लकारः भवति? इति लोट् लकारः खलु। इतः पूर्वं लिट्, लुट्, लृट् ते तु आर्धधातुलकाराः, अतः तत्र रूपाणि न भवन्ति। अतः मूलेपि न दत्तानि, अयमपि न यच्छन्नस्ति। कथयति लङ्याः अवेत् इति मूले अस्ति खलु। अवेत्, अवीयन्, तत्र अवेत् इति उक्तं खलु। अवेत् अवीतां द्विवचनस्य रूपं मूले एव अस्ति अवीयन्। कथयति वि अन् इति स्थिते परत्वात् अडागमात् प्राग् इयङीकृते अडागमः इति भावः। मतान्तरमाः अडागमे सतीति। अडागमे सति अनेकाच्त्वात् यण इति केचित् इति। कथयति लावस्थायाम् अडिति पक्षे इयं बाधित्वा अनेकाच्त्वात् यणि अव्यन् इति केचिदाहुरित्यर्थः। केचिदित्यस्वरसं सूचयति। नाम केचन कथयन्ति, तथा स्वयं नाङ्गीकरोति। तद्बीजन्तु कृतेऽपि अटि यणि कर्तव्ये आभीयतया अटः असिद्धत्वात् अनेकाच्त्वाभावात् यणाभावात् इयङ् एव उचितिति शब्देन्दुशेखरे विस्तरः। अग्रे कथयति अत्रेति। मूले पश्यन्तु। अत्र ईकारोऽपि धात्वन्तरं प्रश्लिष्यते। अस्तु, तद्विषये पश्चात् पश्यामः। आदौ लङ् सर्वाणि रूपाणि वक्तव्यानि खलु। प्रथमपुरुषस्य अवीयन् इति प्रथमपुरुषस्य रूपाणि उक्तानि। ततः
मतभेदेन अव्यन् इत्यपि मध्यमपुरुषे अवेः अवीतम् अवीत अवयम् अवीव अवीम विधिलिङ्गलकारः अपि अस्ति खलु सार्वधातुकलकारः एव तर्हि तत्र वीयात् वीयातां वीयुः वीयाः वीयातं वीयात वीयां वीयाव वीयाम आशीलिङ्गि न भवति लुङि अपि न भवति लृङि अपि न भवति यतो हि त्रयः विलकाराः आर्धधातुकलकाराः इति व्याख्यातुः अभिमतम् एवं ततः अग्रे उच्यते वि ई इति उक्तं खलु अत्र ईकारोऽपि धात्वन्तरं प्रश्लिष्यते वि ई इति अर्थः कस्मिन् अर्थे अस्मिन्नेव अर्थे कस्मिन् अर्थे गतिव्याप्त्यादयः ये अर्थाः उक्ताः तेषु अर्थेषु कथयति वि ई इति सवर्णदीर्घे वी गतीति निर्देशः इति भावः एवं खलु तथा चेत् अयन्तु धातुः सर्वस्मिन्नपि लकारे स्यादेव खलु तत्र तु निषेधः एव न स्यात् खलु वा न वा अतः तत्र तदेव ई इति एति इतः इयन्ति इत्यादीनि रूपाणि भविष्यन्ति एषः तु साक्षात् इयात् इति विधिलिङ्गः आशीलिङ्गः च समानमेव रूपं भवति इति अस्ति कथयन् इत्यस्ति विशेषः सम्यक् अस्तु ततः मध्ये लकाराः सन्ति खलु तेषामपि रूपाणि वदामः किल अस्तु आदौ लटि एति इतः यन्ति एषि इतः एषि ईथः ईथ एमि इवः इवः ईमः लिटि या या इति खलु ततः ईयतुः ईयुः इययिथ ईयथुः ईयतुः इव्युः ईयतुः ईयुः इति प्रथमपुरुषे खलु ईयथुः इय इति मध्यमपुरुषे इयाय इयय ईव ईम इति उत्तमपुरुषे ततः एता एतारो एतारः एतासि एतास्तः एतास्त एतास्मि एतास्वः एतास्मः लृटि एष्यति एष्यतः एष्यन्ति एष्यसि एष्यतः एष्यतः एष्यामि एष्यावः एष्यामः ततः एतु एतात् एतामि लोटि एतु ईतात् ईताम् इयन्तु ईहि ईतात् ईतम् ईत इयानि इयाव इयाम लङि ऐत् खलु ऐत् ईताम् इयन् मानव एः ईतम् ऐः ईतम् ईत अयम् ईव ईम विधिलिङ्ग आशीलिङ्गि च कथयति व्याख्याता विधिलिङ्ग आशीलिङ्गि च समानं रूपमिदं समानं स्कोः संयोगाद्योरन्ते चेति सलोपः तत्र विधिलिङ्गि ईयाताम् इत्यादि आशीर्लिङ्गि तु ईयास्ताम् इति च विशेषः इति तर्हि इयात् इयाताम् ईयुः इयाः इयातम् इयात इयाम् इयाव इयाम आशीलिङ्गि इयात् इयास्ताम् इयासुः इयाः इयास्तम् इयास्त इयासम् इयास्व इयास्म लुङः रूपं दत्तम् ऐषीत् सम्यक् व्याख्याता कथयति सिचिवृद्धिः ऐषीत् ऐष्टाम् ऐषुः ऐषीः ऐष्टम् ऐष्ट ऐषम् ऐष्व ऐष्म लृङि आम् तत्र ऐष्यत् ऐषदम् ऐषन् ऐषः ऐषदम् ऐषत ऐषम् ऐषाव ऐषाम इति प्रश्लिष्टस्य ई धातोः अपि रूपाणि ज्ञातव्यानि सम्यक्
ततः अग्रिमः धातुः वर्तते या प्रापणे इत्यस्ति। तत्र कथयति ननु गच्छति इत्यर्थे याति इति कथम् इत्यतः प्रापणम् इह गतिः मूले उक्तं खलु। निजर्थस्तु अविवक्षितः, निजर्थस्तु अविवक्षितः इति भावः क्व अर्थे। तर्हि प्रपुसरपूर्वात् आप्लु इति धातोः ल्युटि सति प्रापणं नाम णिजन्तात् प्रापणम् इति भवति, परन्तु तस्य अर्थः अत्र विवक्षितः नास्ति इति। अतः गत्यर्थकः एव अयं धातुः। प्रापणमत्र गतिः इति उच्यते। अतः प्रणियात् गतिः नेरगदनदपद इति णत्वं सम्यक्। ततः प्रणियाति, प्राणि इति उपसर्गद्वयं न योजयामः तर्हि याति, द्विवचने यातः, बहुवचने यान्ति। सम्यक्। ततः अग्रे लिट् लकारः भवति। व्याख्यातः कथयति ययौ, ययौ ययतुः ययुः ययाथ ययिथ ययथुः यय ययौ ययीव ययिम इति इमानि रूपाणि भवन्ति। लिटि नैव लुट् अस्ति खलु अग्रे, तत्र व्याख्यातः कथयति याता याता यातारु यातारः यातासि यातास्थः यातास्थ यातास्मि यातास्वः याताः स्मः। ततः लृट् यास्यति यास्यतः यास्यन्ति यास्यसि यास्यथः यास्यथः यास्यामि यास्यावः यास्यामः। ततः लोट्, लोटि तत्र यातु इति रूपं दत्तमस्ति खलु। यातु यातात् यातां यान्तु, या हि यातात् यातं यातयानि यावयामः। सम्यक्। अयात् अयाताम् इति रूपद्वयं लङः प्रदत्तं वर्तते। अयात् अयाताम् इति। ततः बहुवचने कश्चन विशेषः वर्तते। लङश्शाकटायनस्यैव इत्यस्ति। लङः इति षष्ठ्यन्तं, शाकटायनस्य इति अपि षष्ठ्यन्तम् एव इति अव्ययपदं भवति। व्याख्यातः कथयति झेर्जुस् इति आतः इति चानु वर्तते इति। एवं खलु। तदाह आदन्तादिति मूले पश्यन्तु। आदन्तात् परस्य लङो झेर्जुस् वा स्यात् अयुः अयाम् इति। इतः परम् आदन्तेषु आदन्तेभ्यः धातुभ्यः अयमपि कश्चन विशेषः समर्थव्यः। सम्यक्। जुस्वेति शाकटायनग्रहणात् विकल्पलाभिति भावः। एवकारस्तु लिट् च लिङाशिषि इति उत्तरार्थिति भाष्ये स्पष्टम्। न च लोटो लङोतिति अतिदेशात् यान्तु इत्यत्रापि जुस्विकल्पः शङ्क्यः। नित्यङ्गितः इत्यतः ङितः इत्यनुवृत्त्यैव सिद्धेः लङ्ग्रहणस्य लङ्वद्भावमादाय प्रवृत्तिनिवारणार्थत्वात् इदमपि भाष्ये स्पष्टम्। अयान् इति जुसः पक्षे तु अयुः इत्यस्ति एव खलु। ततः अयान् इति कथयति। जुसा भावे रूपं नाम जुस् यस्मिन् पक्षे न भवति तस्मिन् पक्षे इदं रूपम्। इतश्च इकारलोपः अलोन्त्यस्य इत्यनेन तकारस्य च लोपः भवति। एवं खलु इति। तत्र प्रथम न लट्लकारस्य नैव लङ्लकारस्य प्रथमपुरुषस्य इदं रूपं भवति। मध्यमपुरुषे अयाः अयातम् अयात अयाम् अयाव अयाम। विधिलिङ्गकारे मूले यायात् इति रूपं दत्तमस्ति खलु। यायात् यायाताम् इति रूपद्वयं प्रदत्तं वर्तते। यायात् यायातां यायासुः यायाः यायातं यायास्त यायासं यायास्व यायास्म। आशीलिङ्गकारे तत्र अयासीत् नैव आशीलिङ्गकारे यायास्ताम् इति द्विवचनस्य एकं रूपं मूले प्रदत्तं वर्तते। अतः कथं रूपाणि यायात् यायास्तां यायासुः यायाः यायास्तं यायास्त यायासं यायास्व यायास्म। अधुना लुङ्लकारः वर्तते। मूले अयासीत् इति रूपं दत्तमस्ति। व्याख्याता अपि तत् कथयति अयासीत् इति। सम्यक्। कथं रूपाणि अयासीत् अयासिष्ठाम् अयासिषुः
अयासीः अयासिष्टम् अयासिष्ट अयासिषम् अयासिष्व अयासिष्म लृङि अयास्यत् अयास्यताम् अयास्यन् अयास्यः अयास्यतम् अयास्यत अयास्यम् अयास्याव अयास्याम सम्यक्। व्याख्याता तु अग्रे षणाधातुविषये कथयन्नस्ति, परन्तु मूले तावत् भिन्न एव धातुः प्रदत्तः वर्तते, सः च अयम् एवं वर्तते। वा गतिगन्धनयोः इति भवति अग्रिमः धातुः। गन्धनं सूचनम् इति कथयति मूले। तर्हि कथं रूपाणि? तत्र लटि वाति वातः वान्ति वासि वातः वातः वामि वामः वामि वावः वामः इति सम्यक्। ततः लिट् भवति खलु, ववौ ववतुः ववुः, ववाव वविथ ववतुः वव, ववौ वविव वविम लुटि। वातावातारो वातारः वातासि वातास्थः वातास्थः वातास्मि वातास्वः वातास्मः। ततः लोट् वातु वातात् वातां वान्तु वाहि वातात् वातं वात वानि वाव वाम लङ्। अवात् अवाताम् अबुः अवान् लङ्शाकटायनस्यैव, यतो हि आकारान्तः अस्ति अयं धातुः। मध्यमपुरुषे अवाह अवातम् अवात अवाम् अवाव अवाम। लिङि विधिलिङि वायात् वायातां वायुः वायाः वायातं वायात वायं वायाव वायाम। वायुः पश्यन्तु, विधिलिङि पुरुषस्य बहुवचने वायुः इति रूपं। वायुः इति उकारान्तशब्दः अपि भवति खलु पवनार्थे। वायुं वायुः। अस्तु अग्रे वायाः वायातं वायात वायां वायाव वायामः। आशीलिङि वायात् वायास्तं वायासुः वायाः वायास्तं वायास्त वायासं वायास्व वायास्म लुङि अवासीत् अवासिष्टाम् अवासिषुः अवासीः अवासिष्टम् अवासिष्ट अवासिषम् अवासिष्व अवासिष्म लृङि अवास्यत् अवास्यताम् अवास्यन् अवास्यः अवास्यतम् अवास्यत् अवास्यत अवास्यम् अवास्याव अवास्याम। अग्रे अस्ति मूले धातुः भादीप्तौ इति 150-उत्तरसहस्रतमः धातुः। एवं खलु। अयमपि अनिट् वर्तते, अकर्मकः च। भाति भातः भान्ति भासि भातः भातः भामि भावः भामः। बभौ बभतुः बभुः बभाथ बभिथ बभथुः बभ। बभौ बभिव बभिम लुटि बहता बहतारो बहतारः बहतासि बहतास्थः बहतास्थ बहतास्मि बहतास्वः बहतास्मः लृटि भास्यति बहस्यतः बहस्यन्ति बहस्यसि बहस्यतः बहस्यतः बहस्यामि बहस्यावः बहस्यामः लोटि भातु भातात् भातां भान्तु भाहि भातात् भातं भात भानि भाव भाम लङि अभात् अभाताम् अभुः अभान् लङ्शाकटायनस्यैव। अभाः अभातम् अभात अभाम् अभाव अभाम विधिलिङि भायात् भायातां भायुः भायाः भायातं भायात भायं भायाव भायाम। ततः आशीलिङ्लकारे भायात् भायास्तं भायासुः भायाः भायास्तं भायास्त भायासं भायास्व भायास्म लुङि अभासीत् अभासिष्टाम् अभासिषु अभासीः अभासिष्टाम् अभासिष्ट अभासिषम् अभासिष्व अभासिष्म यमनममातां सक्चा। एवं खलु। लृङि अभास्यत् अभास्यताम् अभास्यन् अभास्यः अभास्यतम् अभास्यत अभास्यम् अभास्याव अभास्याम इति एवं रूपाणि। व्याख्याता कथयति षणाधातुर्षोपदेशः। मूले उक्तं खलु षणाशौचे नस्य ष्टुत्वेन णत्वनिवृत्तिः स्नाति स्नायात् स्नेयात् इति
रूपत्रयं कथयति व्याख्याता। लटारभ्य रूपाणि वयं कथयामः। स्नाति स्नातः स्नान्ति स्नासि स्नातः स्नातः स्नामि स्नावः स्नामः। लिटि सस्नं सस्नतुः सस्नुः सस्नाथ सस्निथ सस्नथुः सस्न सस्नं सस्निव सस्निम सस्निव सस्निम। लुटि स्नाता स्नातारु स्नातारः स्नातासि स्नातास्थः स्नातास्थः स्नातास्मि स्नातास्वः स्नातास्मः। लृटि स्नास्यति स्नास्यतः स्नास्यन्ति स्नास्यसि स्नास्यथः स्नास्यथः स्नास्यामि स्नास्यावः स्नास्यामः। लोटि स्नातु स्नातात् स्नातां स्नान्तु स्नाहि स्नातात् स्नातं स्नात स्नानि स्नाव स्नाम। लङि अस्नात् अस्नातां लङशाकटायनस्यैव अस्नुः अस्नाम्। अस्नाः अस्नातम् अस्नात अस्नाम् अस्नाव अस्नाम। विधिलिङि स्नायात् स्नायातां स्नायुः स्नायाः स्नायातं स्नायात स्नायं स्नायाव स्नायाम। आशीर्लिङि तत्र कथयति एषः स्नायात् स्नेयात् इति एत्वं भवति खलु। वान्यस्य संयोगादेः इत्यनेन विकल्पेन एत्वं भवति। अतः स्नायात् स्नायात् स्नेयात् स्नेयास्तां स्नेयासुः स्नेयाः स्नेयास्तं स्नेयास्त स्नेयासं स्नेयासु स्नेयास्मि इति एत्वपक्षे। स्नायात् स्नायास्तां स्नायासुः स्नायाः स्नायास्तं स्नायास्त स्नायासं स्नायास्व स्नायास्म इति एत्वाभावपक्षे रूपाणि भवन्ति। लुङि अस्नासीत् अस्नासिष्टाम् अस्नासिषुः अस्नासीः अस्नासिष्टम् अस्नासिष्ट अस्नासिषम् अस्नासिष्व अस्नासिष्म। ततः लृङि अस्नास्यत् अस्नास्यताम् अस्नास्यन् अस्नास्यः अस्नास्यतम् अस्नास्यता अस्नास्यम् अस्नास्याव अस्नास्याम इति एवं रूपाणि भवन्ति। अग्रे धातुः वर्तते नैव श्रापाके इत्यस्ति। पाकार्थे अयं धातुः भवति। सकर्मकः एवं खलु। अनिट् परस्मैपदी च श्राति श्रातः श्रान्ति श्रासि श्रातः श्रातः श्रामि श्रावः श्रामः। लिटि शश्रौ शश्रुतुः शश्रुः शश्राथ शश्रिथ शश्रथुः शश्रौ शश्रिव शश्रिम। लुटि श्राता श्रातारौ श्रातारः श्रातासि श्रातास्थः श्रातास्थ श्रातास्मि श्रातास्वः श्रातास्मः। लृटि श्रास्यति श्रास्यतः श्रास्यन्ति श्रास्यसि श्रास्यथः श्रास्यथ श्रास्यामि श्रास्यावः श्रास्यामः। लोटि श्रातु श्रातात् श्रातां श्रान्तु श्राहि श्रातात् श्रातं श्रात श्राणि श्राव श्राम। लङि अश्रात् अश्राताम् अश्रुः अश्रान् लङशाकटायनस्यैव अश्राः अश्रातम् अश्रात अश्राम् अश्राव अश्राम। विधिलिङि श्रायात् श्रायास्तां श्रायुः श्रायाः श्रायातं श्रायात नैव श्रायात् श्रायातां श्रायुः श्रायाः श्रायातं श्रायात श्रायां श्रायाव श्रायाम। आशीर्लिङि तदेव अन्यस्य संयोगादेः श्रेयात् श्रेयास्तां श्रेयासुः श्रेयाः श्रेयास्तं श्रेयास्त श्रेयासं श्रेयास्व श्रेयास्म पक्षे एत्वाभावपक्षे श्रायात् श्रायास्तां श्रायासुः श्रायाः श्रायास्तं श्रायास्त श्रायासं श्रायास्व श्रायास्म। लुङि अश्रासीत् अश्रासिष्टाम् अश्रासिषुः अश्रासीः अश्रासिष्टम् अश्रासिष्ट अश्रासिषम् अश्रासिष्व अश्रासिष्म। लृङि अश्रास्यत् अश्रास्यताम् अश्रास्यन् अश्रास्यः अश्रास्यतम् अश्रास्यत अश्रास्यम् अश्रास्याव अश्रास्याम इति इमानि रूपाणि भवन्ति। अग्रे अस्ति द्राकुत्सायां गतौ इत्यस्ति। कुत्सितरूपेण गमनं तस्मिन् अर्थे अयं धातुः। अयमपि अनिट्
कर्मकः परस्मैपदी च। सम्यक्। अतः द्राति द्रातः द्रान्ति द्रासि द्रातः द्रातः द्रामि द्रावः द्रामः। लिटि दद्रौ दद्रुतुः दद्रुः दद्राथ दद्रिथ दद्रुथुः दद्रौ दद्रिव दद्रिम। लुटि द्राता त्रातौ द्रातारः द्रातासि द्रातास्थः द्रातास्थः द्रातास्मि द्रातास्वः द्रातास्मः। लृटि द्रास्यति द्रास्यतः द्रास्यन्ति द्रास्यसि द्रास्यतः द्रास्यतः द्रास्यामि द्रास्यावः द्रास्यामः। लोटि द्रातु द्रातात् द्रातां द्रान्तु द्राहि द्रातात् द्रातं द्रात द्राणि द्राव द्राम। सम्यक्। ततः प्रश्नपदे लङि अद्रात् अद्राताम् अद्राम् अद्रुः लङशाकटायन सीव अद्राः अद्रातम् अद्रात अद्राम् अद्राव अद्राम। विधिलिङि द्रायात् द्रायातां द्रायुः द्रायाः द्रायातं द्रायात द्रायां द्रायाव द्रायाम। आशीलिङि एत्वपक्षे द्रेयात् द्रेयास्तां द्रेयासुः द्रेयाः द्रेयास्तं द्रेयास्तु द्रेयासं द्रेयास्व द्रेयास्म। एत्वभावपक्षे द्रायात् द्रायास्तां द्रायासुः द्रायाः द्रायास्तं द्रायास्त द्रायासं द्रायास्व द्रायास्म। लुङि अद्रासीत् अद्रासिष्टाम् अद्रासिषुः अद्रासीः अद्रासिष्टम् अद्रासिष्ट अद्रासिषम् अद्रासिष्व अद्रासिष्म। लृङि अद्रास्यत् अद्रास्यताम् अद्रास्यन् अद्रास्यः अद्रास्यतम् अद्रास्यत अद्रास्यम् अद्रास्याव अद्रास्याम इति। इमानि रूपाणि द्राधातोः भवन्ति। अग्रे धातुः वर्तते प्सा। प्सा धातुः भक्षणार्थे वर्तते। सम्यक्। अयमपि तदेव सकर्मकः भवति। अकर्मकः न सकर्मकः परन्तु अनिट् परस्मैपदी च। प्साति प्सातः प्सान्ति प्सासि प्सातः प्सातः प्सामि प्सावः प्सामः। लिटि पप्सौ पप्सतुः पप्सुः पप्साथ पप्सिथ पप्सतुः पप्सा पप्सौ पप्सिव पप्सिम। लुटि प्साता प्सातारो प्सातारः प्सातासि प्सातास्थः प्सातास्थ प्सातास्मि प्सातास्वः प्सातास्मः। लृटि प्सास्यति प्सास्यतः प्सास्यन्ति प्सास्यसि प्सास्यथः प्सास्यथः प्सास्यामि प्सास्यावः प्सास्यामः। लोटि प्सातु प्सातात् प्सातां प्सान्तु प्साहि प्सातात् प्सातं प्सात प्सानि प्साव प्साम। लङि अप्सात् अप्साताम् अप्सुः अप्सन् अप्सान् लङशाकटायन सीव अप्साः अप्सातम् अप्सात अप्साम् अप्साव अप्साम। विधिलिङि प्सायात् प्सायादां प्सायुः प्सायाः प्सायातं प्सायात प्सायां प्सायाव प्सायाम। आशीलिङि एत्वपक्षे वान्यस्य संयोगादेः इति खलु। प्सेयात् प्सेयास्तां प्सेयासुः प्सेयाः प्सेयास्तं प्सेयास्त प्सेयासं प्सेयास्व प्सेयास्म। एत्वभावपक्षे प्सायात् प्सायास्तां प्सायासुः प्सायाः प्सायास्तं प्सायास्त प्सायासं प्सायास्व प्सायास्म। लुङि अप्सासीत् अप्सासिष्टाम् अप्सासिषुः अप्सासीः अप्सासिष्टम् अप्सासिष्ट अप्सासिषम् अप्सासिष्व अप्सासिष्म। लृङि अप्सास्यत् अप्सास्यताम् अप्सास्यन् अप्सास्यः अप्सास्यतम् अप्सास्यत अप्सास्यम् अप्सास्याव अप्सास्याम इति इमानि रूपाणि अत्र भवन्ति। ततः अग्रिमः धातुः भवति पारक्षणे। व्याख्याता कथयति एर्लिङि सूत्रे गातिस्थावुभ्यः सिजः परस्मैपदेषु इत्यत्र च विभतेः एव ग्रहणात् एत्वसिजुलुकौ न। सम्यक्। तदाह पायास्ताम् अस्तु। अयम् अग्रिमः विषयः। कः? आशीलिङ्गः विषयः। ततः प्राक्तनानि रूपाणि तु अत्र वक्तव्यान्येव। सकर्मकः अनिट् परस्मैपदी च भवति अयमपि। पातिपातः पान्ति पासिपातः पाथ पामि पावः पामः। लिटि पपौ पपतुः पपुः पपाथ पपिथ पपथुः पप पपौ पपिव पपिम। सम्यक्। लुटि पातापातारौ पातारः पातासि पातास्थः पातास्थ पातास्मि पातास्वः पातास्मः। लृटि पास्यति पास्यतः पास्यन्ति पास्यसि पास्यथः पास्यतः पास्यामि पास्यावः पास्यामः। लोटि पातु पातात् पातां पान्तु पाहि पातात् पातां पातं पात पानि पाव पाम।
लङि अपात् अपाताम् अपुः अपान् लङ्शाकटायनस्यैव अपाः अपातम् अपात अपाम् अपाव अपाम विधिङि पायात् पायातां पायुः पायाः पायातं पायात पायं पायाव पायाम। येन आशीलिङ्गे एतत्प्रसङ्गः नास्ति, यतोहि संयोगादिः नास्ति अयं धातुः। अतः पायात् पायास्तां पायासुः पायाः पायास्तं पायास्त पायासं पायास्व पायास्म इति इमानि रूपाणि। ततः लुङ्लकारः अपासीत् अपासिष्टाम् अपासिषुः अपासीः अपासिष्टम् अपासिष्ट अपासिषम् अपासिष्व अपासिष्म लृङि अपास्यत् अपास्यताम् अपास्यन् अपास्यः अपास्यतम् अपास्यत अपास्यम् अपास्याव अपास्याम इति इमानि रूपाणि अत्र भवन्ति। पायास्ताम् इति कथ्यते मूले अपासीत् अपासीदिति अस्तु इति एते विशेषाः नाम इमानि रूपाणि अस्य धातोः भवन्ति। अग्रे वर्तते रादाने 57-उत्तरसहस्रतमः धातुः भवति। एवं खलु? आम्, अयमपि अनिट्। रातिरातः रान्ति परस्मैपदी च वर्तते, सकर्मकः अपि। रासिराथः राथ रामिरावः रामः इति लट्। लिटि ररौ ररतुः ररुः ररिथ रराथ ररथुः रर ररौ ररिव ररिम। लुटि राता रातारौ रातारः रातासि रातास्थः रातास्थ रातास्मि रातास्वः रातास्मः। लृटि रास्यति रास्यतः रास्यन्ति रास्यसि रास्यतः रास्यतः रास्यामि रास्यावः रास्यामः। लोटि रातुरातात् रातां रान्तुराहिरातात् रातं रातराणि राव राम इत्यस्ति। ततः अरात् अराताम् अरुः अरान् लङ्लकारे अराः अरातम् अरात अराम् अराव अराम विधिङि रायात् रायातं रायुः रायाः रायातं रायात रायां रायाव रायाम अशीलिङि रायात् रायास्तं रायासुः रायाः रायास्तं रायास्त रायासं रायास्व रायास्म लुङि अरासीत् अरासिष्टाम् अरासिषु अरासीः अरासिष्टम् अरासिष्ट अरासिषम् अरासिषु अरासिष्म लृङि अरास्यत् अरास्यताम् अरास्यन् अरास्यः अरास्यतम् अरास्यत अरास्यम् अरास्याव अरास्याम इति इमानि रूपाणि रादाने इति धातोः भवन्ति। इदानीं ला आदाने इति धातुः अस्ति अग्रिमः 58-उत्तरसहस्रतमः धातुः। तत्र लटि लातिलातः लान्ति लासिलातः लाथ लामिलावः लामः। लिटि ललवु ललतुः ललुः ललाथ ललिथ ललथुः लला ललवु ललिव ललिम। लुटि तत्र लाता लातारौ लातारः लातासि लातास्थः लातास्थ लातास्मि लातास्वः लातास्मः। लृटि लास्यति लास्यतः लास्यन्ति लास्यसि लास्यतः लास्यतः लास्यामि लास्यावः लास्यामः। लोटि लातु लातात् लातां लान्तुलाहि लातात् लातं लातलानि लावलाम। लङि अलात् अलाताम् अलान् अलुः अलाः अलातम् अलात अलाम् अलाव अलाम विधिङि लायात् लायास्तां लायुः लायाः लायास्तं लायास्त लायां लाया क्षन्तव्यः विधिङि लायात् लायातं लायुः लायातां लायुः लायाः लायातं लायात लायां लायाव लायाम आशीलिङि लायात् लायास्तां लायासुः लायाः लायास्तं लायास्त लायासं लायास्व लायास्म लुङि अलासीत् अलासिष्टाम् अलासिषुः अलासीः अलासिष्टम् अलासिष्ट अलासिष्म अलासिषम् अलासिष्व अलासिष्म लृङि अलास्यत् अलास्यताम् अलास्यन् अलास्यः अलास्यतम् अलास्यत अलास्यम् अलास्याव
अदास्याम। सम्यक्। तदनन्तरं कथि द्वावपि दाने इति चन्द्रः नाम रा ला एतद्द्वयमपि दाने एव अर्थे वर्तते इति चन्द्रः कश्चन कथयति इति मूलकारेण उक्तम्। सम्यक्। अग्रे अस्ति दापलवने इत्यस्ति। कथयति घुत्वा भावात् शेषे विभाषा इति णत्वविकल्पं मत्वा आह प्रणिदाति प्रणिदाति एवं खलु इत्यस्ति विशेषः। घुत्वा भावात् आशीर्लिङ्गि एत्वम् एवं खलु। घुत्वा भावात् आशीर्लिङ्गि एत्वं भवति। लुङि लुक्चना इति मत्वा आह दायास्ताम्। अस्तु, दायास्ताम् इति विषयस्तु अग्रिमः। आशीर्लिङ्गः विषयः अस्ति। आशीर्लिङ्गान्तानि रूपाणि वा सकृत् वदामः। लटि दाति दातः दान्ति पकारस्य संज्ञा भवति खलु। दासि दातः दाथ दामि दावः दामः। लिटि ददौ ददतुः ददुः ददिथ ददाथ ददतुः ददौ ददिव ददिमः। लुटि दाता दातारौ दातारः दातासि दातास्थः दातास्थ दातास्मि दातास्वः दातास्मः। लृटि तत्र दास्यति दास्यतः दास्यन्ति दास्यसि दास्यतः दास्यतः दास्यामि दास्यावः दास्यामः। लोटि दातात् दातु दातां दान्तु दाहि दातातु दातं दातदानि दावा दाम। लङि अदात् अदाताम् अदुः अदाम् अदाह अदातम् अदात अदाम् अदाव अदाम। विधिलिङि दायात् दायातां दायुः दायाः दायातं दायात दायासं दायासु दायां दायाव दायाम। सम्यक्। दायास्ताम् इति मूले उक्तं खलु। तत्र व्याख्यायामपि विशेषः पठितः यत् घूत्वा भावात् आशीर्लिङ्गि एत्वं लुङि च नेति मत्वा आह दायास्ताम्। अस्तु, दायास्तां दाया अर्थात् दायात् दायास्तां दायासु दायाः दायास्तं दायास्तु दायासं दायास्व दायास्म। तदनन्तरं लुङ्लकारः अदासीत् इति एकं रूपं मूले उक्तं वर्तते, व्याख्यात्रापि उक्तं वर्तते। तर्हि कथं रूपाणि? अदासीत् अदासिष्टाम् अदासिषुः अदासिः अदासिष्टम् अदासिष्ट अदासिषम् अदासिष्व अदासिष्म। सम्यक्। ततः अग्रे भवति लकारः लृङ्लकारः। अतः अदास्यत अदास्यतम् अदास्यन् अदास्यः अदास्यतम् अदास्यत अदास्यम् अदास्याव अदास्याम। सम्यक्। इति इमानि रूपाणि अत्र भवन्ति। ततः अग्रे अग्रिमः धातुः पठनीयः। व्याख्याता कथयति ख्याप्रकथने षष्ट्युत्तरसहस्रतमः धातुः प्रकथनार्थपरः। प्रकृते प्रकथनं नाम कथनमेव, प्रकृष्टतया कथनम् इति वा। सम्यक्। अयं सार्वधातुकमातृविषयः कथ्यते। अयं न त्वार्धधातु इत्यर्थः कुत इत्यतः सस्थानत्वमिति। सस्थानत्वं नमः ख्यात्रे इति किञ्चन वार्तिकम् अत्र उच्यमानं वर्तते। इदं वार्तिकं वयं सविस्तरम् अग्रिमे पाठे पठिष्यामः। सम्यक् इति अस्ति। भवतु। एवञ्च अद्यतनपाठे एतावानेव विषयः भवतु। मङ्गलं कुर्मः। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः
प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते अदादिप्रकरणस्यास्य अस्माकं क्रमे नवमः एषः पाठः सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विचारमादाय पुनः उपस्थिताः भवामः। नमः सर्वेभ्यः श्रोतृभ्यः।